दशमस्कन्धः अथ पञ्चाशीतितमोऽध्यायः 85th chapter from श्लोका 22 श्रीभगवानुवाच वचो वः समवेदार्थं तातेतत् उपमन्महे यन्नः पुत्रान् समुद्दिश्य तत्त्वग्राम उदाहृतः अहं यूयम् असौ वार्य इमे च द्वारकौकसः सर्वेऽप्येवं यदुस्वेष्ट विमृश्या सदा सचराचरम् आत्मा ह्येकः स्वयं ज्योतिः नित्योऽन्यो निर्गुणो गुणैः आत्मसृष्टैः तत्कृतेषु भूतेषु बहुधेयते आत्मसृष्टैः खं वायुज्योतिरापो भूः तत्कृतेषु यथाशयम् आविस्तिरोऽल्पभूर्येको नानत्वं यात्यसौ अपि श्रीशुक उवाच एवं भगवता राजन् वसुदेव उदाहृतम् श्रुत्वा विनष्टनानादिस्तूष्णीं प्रीतमना अभूत् अथ तत्र कुरुश्रेष्ठ देवकी सर्वदेवता श्रुत्वा नीतं गुरोः पुत्रम् आत्मजाभ्यां सुविस्मिता
चत्वारीतं पुरोपुत्रं आत्मराभ्यां सुविस्मिता श्रुत्वारीतं पुरोपुत्रं आत्मराभ्यां सुविस्मिता अथ तत्र पुरुषश्रेष्ठदेवकी सर्वदेवता श्रुत्वारीतं पुरोपुत्रं आत्मराभ्यां सुविस्मिता कृष्णरामौ समाश्राव्य पुत्रान् कंस विहिंसितान् स्मरन्ती कृपणं प्राह वैक्लव्याद् अश्रुलोचना देवक्युवाच राम रामाप्रमेयात्मन् कृष्ण योगेश्वरेश्वर वेदाहं वां विश्वसृजाम् ईश्वरो आदिपुरुषो कालविध्वस्तसत्त्वानां राज्ञाम् उच्छप्रवर्तिनाम् भूमेर्भारायमानानाम् अवतीर्णो किलाद्य मे यस्यांशांशांशभागेन विश्वोत्पत्तिलयोदयाः भवन्ति किल विश्वात्मन्तं त्वाद्याहं गतिं गता चिरामृतसुतादाने गुरुणा कालचोदितौ आनिन्यतु पितृस्थानात् गुरवे गुरुदक्षिणा तथा मे कुरुतं कामं युवां योगेश्वरेश्वरौ भो
भोजराज हतान् पुत्रान् कामये द्रष्टुमाहृतान् ऋषिरुवाच एवं संजोदितौ मात्रा रामकृष्णश्च भारत सुतलं संविविशतुः योगमायाम् उपाश्रितौ तस्मिन् प्रविष्टा उपलभ्य दैत्यराडे विश्वात्मदेवं सुतरां तथात्मनः तद्धर्शनाह्लाद परिप्लुताशयः सद्यः समुत्थाय नाम सान्वयः तयो समानीय वरासनं मुदा निविष्टयोस्तत्र महात्मनोस्तयोः दधार पादावनिज्य तज्जलम् सवृन्द आब्रह्म पुनत्यदम्बुः समर्हयामास सतौ विभूतिभिः महार्घवस्त्राभरणानुलेपनैः ताम्बूलदीपामृतभक्षणादिभिः स्वगोत्रवित्तात्मसमर्पणेन च
स इन्द्रसेनो भगवत्पदाम्बुजम् इन्द्रसेनो भगवत्पदाम्बुजम् इन्द्रसेनो भगवत्पदाम्बुजम् बिभ्रन्मुहुः प्रेम विभिन्नया धिया बिभ्रन्मुः प्रेम विभिन्नया धिया बिभ्रन्मुः प्रेम विभिन्नया धिया उवाच आनन्दजलाकुलेक्षणः उवाच आनन्दजलाकुलेक्षणः उवाच आनन्दजलाकुलेक्षणः प्रहृष्टरोमा नृपगद्गदाक्षरम् बलिरुवाच नमोऽनन्ताय बृहते नमः कृष्णाय वेधसे आनन्दाय बृहते नमः कृष्णाय वेधसे नमो आनन्दाय बृहते नमः कृष्णाय वेधसे साङ्ख्ययोगवितानाय ब्रह्मणे परमात्मने साङ्ख्ययोगविधानाय ब्रह्मणे परमात्मने साङ्ख्ययोगविधानाय ब्रह्मणे परमात्मने बलिरुवाच नमोऽनन्दाय बृहते नमः कृष्णाय वेधसे साङ्ख्ययोगविधानाय ब्रह्मणे परमात्मने दर्शनं वां हि भूतानां दुष्प्रापं चाप्य दुर्लभम् रजस्तमस्वभावानां यन्नः प्राप्तो यदृच्छया दैत्यदानवगन्धर्वाः सिद्धविद्याद्रचारणाः यक्षरक्षः पिशाचाश्च भूतप्रमथनायकाः विशुद्धः सत्त्वदान्यद्धा त्वयि शास्त्रशरीरिणी नित्यं निबद्धवैरास्ते वयं चान्ये च तादृशाः केचनोद्बद्धवैरेण भक्त्या केचन कामतः न तथा सत्त्वसंरब्धाः सन्निकृष्टासुरादयः
तथा सत्त्वसंरब्धाः निकृष्टासुरादयः न तथा सत्त्वसंरब्धाः निकृष्टासुरादयः कीर्तनोद्बद्धवैरेण भक्त्या केचन कामतः न तथा सत्त्वसंरब्धाः निकृष्टासुरादयः इदमित्तमिति प्रायः तव योगेश्वरेश्वर न विदन्त्यपि योगेश योगमायां कुतो वयम् तन्नः प्रसीद निरपेक्ष विमृग्य युष्मत्पादारविन्द दिश नान्यगृहान्धकूपात् निष्क्रम्य विश्वशरणाङ्ग्युरुप उपलब्धवृत्तिः शान्तो यथैक उत सर्वसखैश्चरामि साध्यस्मानीशितव्येष निष्पापान् कुरु नः प्रभो पुमान्यत् श्रद्धया तिष्ठन् चोदनाया विमुच्यते श्रीभगवानुवाच आसन्मरीचे षट्पुत्रा ऊर्णाय प्रथमेन्तरे देवाकं जहसुर्वीक्ष्य सुतां यभितुमुद्यतम् तेनासुरीम् अगन्योनिम् अधुना वध्य कर्मणा हिरण्यकशिपोर्जाता नीतास्ते योगमायया देवक्या उदरे जाता राजन् कंस विहिंसिताः
पुत्रान् शोचत्यात्मजान् स्वान्त इमे ध्यासते अन्तिके इत एतान् प्रणेष्यामः मातृशोकापनुत्तये ततः शापाग्निर्मुक्ता लोकं यास्यन्ति विज्वराः परोद्गीतः परिष्वङ्गः पतङ्ग क्षुद्रभृद्घृणी चडिमे मत्प्रसादेन पुनर्यास्यन्ति सद्गतिम् इत्युक्त्वा तान् समादाय इन्द्रसेनेन पूजितौ पुनर्द्वारवतीमेत्य मातुः पुत्रा न यच्छता तान् दृष्ट्वा बालकान् देवी पुत्रस्नेहस्तुतस्तनी परिष्वज्याङ्कमारोप्य मूर्ध्नि अजिग्रद् अभीक्ष्णशः अपाय यत्स्तनं प्रीता सुतस्पर्शः परिप्लुता मोहिता मायया विष्णोर्यया सृष्टिः प्रवर्तते पीत्वामृतं पयस्तस्या पीतशेषं गदावृतः नारायणांग संस्पर्श प्रतिलब्धात्मदर्शनाः तेन
नमस्कृत्य गोविन्दं देवकीं पितरं बलम् इषतां सर्वभूतानां ययुर्धामदिवौकसाम् तं दृष्ट्वा देवकी देवी मृतागमन निर्गमम् मेने सुविस्मिता मायां कृष्णस्य रचितां नृप एवं विधान्यद्भुतानि कृष्णस्य परमात्मनः वीर्याणि अनन्तवीर्यस्य सन्त्यनन्तानि भारत सूत उवाच य इदम् अनुशृणोति सावयेद्वा मुरारेः चरितममृतकीर्तेर्वर्णितं व्यासपुत्रैः जगदगविदलं तद्भक्तसत्कर्णपूरम् भगवति कृतचित्तो याति तत्क्षेमधाम इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे मृताग्रजानयनं नाम 85तमोऽध्यायः। नमः।